ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तत् सुकृत् स्मरामः। वयं सर्वसमासशेषप्रकरणे भवामः। तत्र च प्रकरणस्यास्य प्रथमः पाठः विगतः पाठः आसीत्। सः पाठः अस्माभिः पठितः। ततश्च तत्र कृताः विचाराः अस्माभिः केचन पठिताः। समाससम्बद्धपूर्वप्रकरणेषु ये विचाराः अस्माभिः पठिताः तत्सम्बद्धाः विशिष्टाः नियमाः एव अस्माभिः तावता अस्मिन् प्रकरणे पठ्यमानाः वर्तन्ते। तत्र पञ्चवृत्तयः भवन्ति। वृत्तिः नाम का, तत्र विग्रहः नाम कः, तस्य कतिविधत्वं, लौकिकः अलौकिकः, लौकिकस्य किं लक्षणम् अलौकिकस्य किं लक्षणम् इति विषयः पठितः। समासभेदाः ज्ञाताः। तत्र सर्वत्रापि प्रायोवादः भवति इति अस्माभिः गतपाठे पठितं। ततश्च तत्र समासः केषां कैः सह भवति इति विचारः कश्चन आरब्धः वर्तते। उद्ग्रन्थस्य कारिकां सुपां सुपा तिङां तिङा इत्यादिम् आदाय सुपां सुपा तिङां नाम्ना धातुनाथ तिङां तिङा सुबन्तेन इति विज्ञेयः समासः षड्विधो बुधैः इति तत्र अस्माभिः पठितम्। ततश्च तत्रापि अस्माभिः सुपां सुपा सुपां तिङा सुपां सुपा सुपां तिङा इत्यनयोः द्वयोः उदाहरणानि दृष्टानि, मूलेपि उक्तानि। सुपां सुपा इत्यस्य उदाहरणं राजपुरुषः, सुपां तिङा इत्यस्य उदाहरणं पर्यभूषयत्। सुपां नाम्ना इत्यत्र विचारः प्रचलति स्म। तस्यापि किञ्चित् अस्माभिः आरम्भः कृतः, परन्तु तत्र विशेषः यः अस्माभिः पूर्वं पठितः तत्पुरुषप्रकरणे तं स्मारयन् व्याख्याता अग्रे कथयन्नस्ति। किं नाम्नेति पश्यन्तु। कथयति सुपां प्रातिपदिकत्वेन। नाम प्रातिपदिकं, नाम अर्थात् प्रातिपदिकं, शब्दस्वरूपं वा इति। अस्तु, सुपां प्रातिपदिकेन समासे उदाहरणं वक्ष्यते इत्यर्थः। किम् उदाहरणं? मूले पश्यन्तु। कुम्भकारः इति, कुम्भं करोति इति कुम्भकारः इति अस्माभिः रूपसिद्धिः कृता। कथयति उपपदमतिम् इति कुम्भस्य इति षष्ठ्यन्तस्य कार इति प्रातिपदिकेन समासः इति। षष्ठ्यन्तस्य कार इत्यनेन समासः युज्यते वा? कुम्भस्य षष्ठ्यन्तस्य कार इति नाम कुम्भस्य कारः कुम्भकारः इति। तथा चेत् षष्ठीसमासः खलु प्रसूयेत। अतः एतादृशवाक्यकथने किं स्वारस्यं स्यात्? व्याख्यातुः। यतः वयं तु तत्र द्वितीयान्तम् उपपदं स्वीकृत्य ततः समासं खलु कुर्मः, न वा?
अतः तत्र षष्ठ्यन्तस्य इति तु न वक्तव्यं वस्तुतः। सत्यं सत्यं सत्यम् अस्माभिः पठितमासीत्, तत्र ङस् एव भवति, सिद्धान्ततः पठितमासीत् इति स्मरेयुः भवन्तः। कुम्भकार इति रूपसाधनवेलायाम् अहं स्मारयामि, स्थीयताम्। तत्र उपपदमतिङ् इति सूत्रपठनसमये मूलेव कुम्भं करोति इति कुम्भकारः, ततः परं कुम्भ अस् अस् अर्थात् ङस् इति अस्ति, तत्र कुम्भ अस् कार इत्यलौकिकप्रक्रियावाक्यम् इति उच्यते स्म खलु। कुतः तर्हि तत्र आशङ्क्यते कुम्भं करोति इति कथं विग्रहप्रदर्शनम्, अतिङन्तः समासः इत्युक्तत्वात्। नाम कुम्भं करोति, करोति इति तत्र क्रियापदम् अस्ति खलु। अतः एवं रीत्या विग्रहः न युज्यते, तिङन्तेन सह तु समासः न भवति, क्वचिदेव भवति, परन्तु सर्वत्र न भवति, अत्र तु नास्ति। नियमस्तु एषः एव, सुबन्तं सुबन्तेन सह समस्यते इति खलु। अतः तत्र कुम्भ अस्कार इति विग्रहः अलौकिकविग्रहः प्रयुज्यते। यत् कुम्भ इति पदस्य कार इत्यनेन सह तत्र समासः भवति। कुम्भं करोति इति तु तत्र अर्थकथन तदर्थप्रदर्शनमात्रमेव वर्तते। कुम्भकारः इति पदस्य अर्थप्रदर्शनं मात्राय तत्र कुम्भम् इति द्वितीयान्तं स्वीक्रियते इति एषः विषयः अस्माभिः पूर्वं विस्तरेण पठितः अस्ति। सद्यः तत्र शङ्का उत्पन्ना, अतः पुनः सः विषयः स्मृतः, तावदेव। किञ्च द्वितीयान्तं तत्र कुतः स्वीक्रियते, तत्र द्वितीयान्ततया कर्मण्यण् इत्यनेन तत्र कर्मणि उपपदे धातोः अण् इति प्रत्ययः भवति। सः विषयः भिन्नः, सः तु कृतां विषयः। अण् इति कृतप्रत्ययः, अतः कृतप्रत्ययस्थः सः विषयः, अथवा कृतप्रत्ययविधानाय सः विषयः आश्रीयते। प्रकृते तु यदा तु समासः कर्तव्यः तदा तु कुम्भ अस् कुम्भङस् इति षष्ठ्यन्तमेव तत्र स्वीक्रियते। एवं किल। तर्हि तत्र प्रकृते कः विचारः अस्ति नाम कुम्भस्य षष्ठ्यन्तस्य उपपदमदिङ् इति कुम्भस्य षष्ठ्यन्तस्य कार इति प्रातिपदिकेन समासः भवति इति। तर्हि पश्यन्तु, अत्र सुपां नाम्ना इत्यस्य उदाहरणं भवति। कुम्भस्य इति सुबन्तं वर्तते, ङस् तत्र वर्तते, कार इति तत्र नाम वर्तते, पदं नास्ति, नाममात्रं वर्तते, नाम प्रातिपदिकमात्रं वर्तते। तच्च कथं ज्ञायते इति चेत् गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषया ज्ञायते। सा च परिभाषा अपि कथम् उत्पन्ना इति चेत् उपपदमतिङ् इत्यत्र अतिङ्ग्रहणेन उत्पन्ना। सः विषयः अस्माभिः विस्तरेण उपपदमतिङ् इति सूत्रपठनसमये पठितः वर्तते। किञ्च तया परिभाषया किं साध्यते इति चेत् तया परिभाषया तदेव अश्वक्रीति व्याघ्री इत्यादयः ये प्रयोगाः वर्तन्ते, तेषु प्रयोगेषु अव्यवस्थातः प्रयोगाणां रक्षणं क्रियते, अपेक्षितप्रयोगाः लभ्यन्ते। ते च कथं लभ्यन्ते इति सर्वम् अपि अस्माभिः विस्तरेण पूर्वं पठितं वर्तते। प्रकृते यदि कस्यचित् सुबन्तस्य अथवा गतिकारकोपदानाम् इत्येतेषु कस्यचित् सुबन्तरूपेण कृदन्तेन सह समासः भवति, तर्हि अनिष्टप्रयोगाः लभ्यन्ते। टावन्ताः प्रयोगाः, व्याघ्रा अश्वक्रीता इत्यादयः टावन्ताः प्रयोगाः लभ्यन्ते। तन्न लभ्येरन् इत्येतत् कृत्वा तत्र प्रातिपदिकेन एव सह समासवचनं भवति। नाम सुबुत्पत्तेः पूर्वमेव तत्र समासवचनं भवति। सुबुत्पत्तेः पूर्वं तु प्रातिपदिकत्वम् एव भवति तस्य पदस्य, नामत्वम् एव भवति तस्य पदस्य। अतः तत्र एवं रीत्या सुपां नाम्ना अपि समासाः दृश्यन्ते।
विशेषस्मरणाय भवन्तः पुनः गत्वा उपपदमतिङ् इत्यत्र बुद्धिं कर्तुं शक्नुमः। सर्वोऽपि विषयः पुनः स्पष्टः भवति। भवद्भिः पठितः इति कृत्वा पुनः सः विषयः अत्र विस्तरेण न उच्यते। भवतु नाम अग्रे कथयति धातुनेति। मूले उक्तं खलु धातुना क्व अन्वयः सुपाम् इत्यत्र अन्वयः सुपां धातुना नाम सुपां धातुना सह अपि समासः भवति इति कथयति अग्रे सुपां धातुना समासे उदाहरणं वक्ष्यते इत्यर्थः। किम् उदाहरणं कटप्रूरिति तत्र कथयति अग्रे क्विवचि प्रच्छायतस्तु कटप्रुजृषीणां दीर्घो सम्प्रसारणञ्च इति वार्तिकेन प्रूगतौ इति धातुना समासः निपातितः। कट इति शब्दस्य प्रू इति धातुना सह प्रूगतौ इति धातुः वर्तते तेन धातुना केवलेन धातुना सह समासः निपातितः वर्तते केन वार्तिकेन एवं खलु न तु तिङन्तेन उपपदसमासम् इति भ्रमितव्यं। नाम प्रकृते यथा अस्माभिः कुम्भं करोति इत्यादि साधितं कुम्भं करोति इति तिङन्तात् कार इति यथा निर्मीयते स्म तद्वद् एव प्रकृते अपि कटप्रू इत्यत्र तिङन्तेन उपपदसमासव्यवस्था न भ्रमितव्या। कुतः कथयति क्विविधौ इह सप्तमी निर्देशाभावेन उपपदत्वाभावात् इति। एतेन क्विप् क्रियते खलु वार्तिकेन क्विवचि प्रच्छाय इत्यनेन वार्तिकेन क्विविधौ अत्र सप्तमी निर्देशाभावेन नाम सप्तम्याः तत्र सप्तमी निर्देशत्वं नास्ति एवं खलु वचि प्रच्छायतस्तु कट प्रू जूषीणाम् एवं रीत्या तत्र षष्ठी उक्ता वर्तते कर्मणि अण् इतिवत् तत्र सप्तमी नास्ति सप्तमी निर्देशत्वं नास्ति। अतः उपपदत्वमेव न लभ्यते। उपपदत्वमेव यदि न लभ्यते तर्हि प्रकृते उपपदसमासोऽपि नास्ति एवं खलु। उपपदसमासः नास्ति इति कृत्वा तर्हि कथमत्र समासः वक्तव्यः इति चेत् क्वचिद् वार्तिकादिषु निपातनवशात् कस्यचित् सुबन्तस्य कट इत्यादि सुबन्तस्य केवलेन धातुना सह अपि समासः क्रियते। समासं विधाय ततः क्विवादयः उत्पद्यन्ते ततः पदनिष्पत्तिः जायते इति तत्र सुपां धातुना केवलेन धातुना सह समासस्य इदम् उदाहरणं। विशेषेण एतद् वार्तिकगतः विषयः कृत्सु स्पष्टः भविष्यति। कृदन्तप्रकरणं यदा वयं पठिष्यामः तत्र स्पष्टः भविष्यति। सामान्येन उपपदसमास सम्बन्धवशात् कृतां सामान्यः परिचयः अस्माकम् अस्ति एव नाम कथं कथं ते प्रवर्तन्ते इति। भवतु अग्रे कथयति अथ सुपां धातुनोदाहरणान्तरमाह इति। नाम ये सुपः वर्तन्ते तेषां धातुना सह समासस्य अन्यद् उदाहरणं कथयति। किम् अजस्रम् इति मूले उक्तवान् खलु। अजस्रं तत्र कथयति नमिकम्पिस्म्य जसकमहिंसदीपोरः इति सूत्रे रप्रत्ययविधौ जसधातुना सह नै समासः निपातितः इति। अजस्रम् इत्यत्र खलु जसधातुः भवति नै जस् तस्मात् एतेन सूत्रेण र इति प्रत्ययः क्रियते। तर्हि अत्र आदौ नै इत्यस्य धातुना समासः क्रियते ततः र इति प्रत्ययः विधीयते। केन सूत्रेण सूत्रं भवतां पुरतः उक्तमेव नमिकम्पी जसि इत्यादि। नम्यादिभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु रः प्रत्ययः भवति। अयमपि प्रत्ययः यः वर्तते सः
कृदधिकारे पठितः कृत् प्रत्ययः एव वर्तते, अतः प्रकृते न न इति पदपूर्वकत्वात् तत्र यः अयं धातुः वर्तते जस् धातुः, तयोः आदौ समासः क्रियते, नाम सुपां धातुना इति नियमवशात्। नियमश्च तत्र सूत्रादिषु निपातनवशात् भवति अयं नियमः। सुपां धातुना सह समासः भवति इति पृथक्तया तत्र एतादृशं नियमं कर्तुं तत्र सूत्रं नोक्तं वर्तते। तद् निपातनादिना ज्ञायते, सर्वापि व्यवस्था निपातादिना ज्ञायते। अतः प्रकृते अजस्र अजस्र इति प्रयोगः सिद्ध्यति इत्यर्थः। अतः एवं रीत्या सुबन्तानां धातुभिः सह अपि समासाः दृश्यन्ते कृदन्तेषु। अग्रे तिङान् तिङा, मूले उक्तं खलु तिङान् तिङा, अथ तिङान् तिङा नाम तिङः ये वर्तन्ते तेषां तिङा नाम तिङन्तैः सह समासः भवति, अथवा तिङन्तेन सह समासः भवति, तिङन्तानां तिङन्तेन समासः भवति। सर्वत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति पूर्वम् उक्तमेव वर्तते। एवं किल। अतः किं कथयति अग्रे पश्यन्तु। तिङान् तिङेति समासे उदाहरणं वक्ष्यते इत्यर्थः। एवं किल। तत्र कथयति पिबत खादतेति उदाहरणम् अस्माभिः पठितं वर्तते। मयूरव्यंसकादयश्च इति यदा सूत्रं पठितं तदा वयं जानीमः अत्र किं किं निपादितं, किं क्रियापदद्वयं नाम किं तिङन्तद्वयं स्वीकृतम् इति सर्वापि स्पष्टता अस्माकम् अस्ति। कथयति मयूरव्यंसकादित्वात् तिङन्तस्य तिङन्तेन समासः, पिबति इति तिङन्तस्य खादति इति तिङन्तेन सह समासः भवति। अन्यानि अपि विधानानि तत्र गणे पाठसामर्थ्यात् निपात्यन्ते। समीचीनम्। अयमपि विषयः स्पष्टः। अग्रे कथयति तिङान् सुपेति। तृतीयपादे द्वितीयपादे किमुक्तं, तृतीये पादे किमुक्तं कारिकायाः सुबन्तेन इति, नाम तिङान् सुबन्तेन समासः भवति इत्यर्थः। समासे उदाहरणं वक्ष्यते इत्यर्थः। किमुदाहरणं तत्र मूले पश्यन्तु। कृन्तविचक्षणेति, मूले किमुक्तं कृन्तविचक्षणेति यस्यां, कृतन्तविचक्षणेति यस्यां क्रियायां सा कृन्तविचक्षणा इति। तर्हि प्रकृते कृन्त इति क्रियापदं वर्तते लोट्लकारस्य मध्यमपुरुषस्य एकवचनस्य। विचक्षण इति विचक्षण इति शब्दस्य सम्बोधने प्रथमाविभक्तेः एकवचनान्तं सुबन्तं वर्तते। समीचीनं। कथयति अग्रे पश्यन्तु, अर्थं कथयति। हे विचक्षण कृन्त कृति छेदने, नाम छिन्धि इत्यर्थः, छेदनं कुरु इत्यर्थः। हे विचक्षण कृन्त। अग्रे कथयति इह तिङन्तस्य सुबन्तेन समासः कथम् इत्यत आह खलु। कृन्त इति एकं तिङन्तपदं वर्तते, विचक्षण इति सुबन्तं त्वं भजते। कथयति एहीडादय इति, नाम एहीडादयः अन्यपदार्थे इति मयूरव्यंसकादौ पाठात् समासः इति। नाम यथा तत्र एहि ईड, एहि ईडस्व इति किमपि पठितमासीत् खलु। एहि ईडे इति विग्रहः तत्र दृष्टः आसीत् इति। तत्र ते एहीडादयः शब्दाः अन्यपदार्थे, नाम अन्यपदार्थे उपयुज्यन्ते इति मयूरव्यंसकादयौ पाठात् समासः। नाम यथा तत्र एहीडादयः इत्येते
पठिताः वर्तन्ते शब्दाः, तद्वद् अयमपि शब्दः कः? कृन्तविचक्षण, नाम कृन्तविचक्षण इति यस्यां क्रियायां भवति सा क्रिया कृन्तविचक्षणा क्रिया भवति, एवं खलु? नाम साक्षात् तथैव यथा तत्र मयूरव्यंसकादिगणे एहि ईडे एवं रीत्या यस्मिन् कर्मणि प्रवर्तते तत्कर्म एहीडं कर्म भवति इति अन्यपदार्थे अस्माभिः मयूरव्यंसकादिगणे एकं गणसूत्रं पठितमासीत्, भवन्तः स्मरेयुः, एहीडादयो अन्यपदार्थे। अतः तद् सूत्रनियमानुसारम् एहिडादयः तत्र आदि इति शब्द सामर्थ्यात् तत्र अस्माभिः प्रकृते अपि कृन्तविचक्षण इत्यत्रापि तत्र अन्यपदार्थे समासः ज्ञातव्यः मयूरव्यंसकादिगणे पाठसामर्थ्यात्। कृन्तविचक्षणा इति प्रयोगः अपि तस्मिन् गणपाठे पठनीयः। सः गणः आकृतिगणः, नाम प्रयोगान् अनुसृत्य तस्य प्रवृत्तिः भवति। अतः तत्र अस्य पाठं कृत्वा प्रयोगाः अस्माभिः ज्ञेयाः इत्यर्थः। अग्रे केचन विचाराः कथ्यमानाः वर्तन्ते व्याख्यात्रा, तानपि शृणुमः। एतावत्पर्यन्तं मूले विचारितः विचारः, कृतः विचारः तु स्पष्टः स्यात् भवताम् इति भावयामि। अस्तु, कथयति अत्र सुपां तिङा इत्यनेनैव तिङां सुबन्तेन इत्यस्यापि ग्रहणात्, एवं खलु? सुपां तिङा पूर्वमुक्तं खलु कारिकायाम्। अतः तेनैव तिङां सुपा, यथा कृन्तविचक्षण इत्यत्र इत्यस्यापि ग्रहणात् समासस्य षड्विधत्वं चिन्त्यं, नाम पञ्चविधाः एव समासाः वक्तव्याः इति। कुतः? सुपां तिङा इति उच्चार्यते सति तिङा सुबन्तेन समासः भवति इति। नाम तिङा सुबन्तेन समासः भवति नाम तत्र तिङन्तानि पदानि सुबन्तपदैः सह समस्यन्ते। पूर्वमस्माभिः उदाहरणानि दृष्टानि। एवं किल? तर्हि तेनैव प्रकृतेपि निर्वाहः कर्तव्यः। सुपां तिङा इति भेदः एषः भवति। तत्र तिङां सुपा इति समासः उक्तः, सुबन्तैः सह समासः उक्तः। अत्र सुपां तिङन्तेन सह समासः उक्तः। विषयद्वयमपि अत्र अन्तर्भवति खलु। वयम् अत्र यदा सुपां तिङन्तैः सह समासः कर्तव्यः भवति तदा तु पूर्वपदं सुबन्तत्वेन स्वीकुर्मः, उत्तरपदं तिङन्तत्वेन स्वीकुर्मः। तत्रैव वैपरीत्यं कुर्मः। पूर्वपदं तिङन्तम्, उत्तरपदं सुबन्तम्। अतः एवं रीत्या तिङां सुबन्तेन सह समासे सिद्धे समासाः षड्विधाः भवन्ति, अथवा समासानां षड्विधत्वं भवति इति चिन्त्यं। नाम पञ्चविधत्वमेव वक्तुं शक्यते स्म खलु इति अयं कथयति। तत्र अग्रे कथयति पञ्चविधत्वमेव युक्तम् उभयत्रापि सुप्तिङन्त किं कथयति सुप्तिं घटितत्वात् अविशेषादित्याहुः। उभयत्रापि एकं पदं सुबन्तं भवति, एकं पदं तिङन्तं भवति। सुपां तिङा इति उच्चार्यते सति वा तिङा सुबन्तेन इति उच्चार्यते सति वा एकं पदं सुबन्तं भवति, एकं पदं तिङन्तं भवति। यत्र यथा अपेक्षा वर्तते तथा पूर्वपदं सुबन्तं स्वीकरिष्यते, उत्तरपदं तिङन्तं स्वीकरिष्यते, अथवा पूर्वपदं तिङन्तं स्वीकरिष्यते, उत्तरपदं सुबन्तं स्वीकरिष्यते। अतः पञ्चविधाः एव समासाः वक्तव्याः इति कथयति एषः। अन्ये तु केचन जनाः सुपां तिङा इत्यनेन
यदुक्तं तत् सम्यगेव अस्ति। किं कथयन्ति, अन्ये केचन सुबां तिङन्तेन, नाम सुबन्तानां तिङन्तेन सुबन्तपूर्वपदकतिङन्तोत्तरपदकसमासस्य ग्रहणं। नाम पूर्वपदं प्रकृते सुबन्तमेव, तेन सुबन्तेन पूर्वपदेन सह उत्तरपदं यदा तिङन्तं भवति तदा समासः भवतु। एतदर्थं सुपां तिङा इति वक्तव्यम्। एवमेव तिङां सुबन्तेन तु तिङन्तपूर्वपदकसुबन्तोत्तरपदकसमासस्य ग्रहणम् इत्याहुः। तर्हि सुपां तिङां सुपा इति वचनस्य अपि अयमभिप्रायः अस्ति। नाम यत्र पूर्वपदं तिङन्तं भवति तस्य तिङन्तस्य उत्तरपदेन सह समासः भवतु। केवलं सुपां तिङा इति उच्चारिते सति पूर्वपदं तिङन्तं भवतु उत्तरपदं सुबन्तं भवतु इति अर्थः न लभ्यते खलु। एवमेव तिङां सुपा इत्युच्चारिते सति पूर्वपदं सुबन्तं भवतु उत्तरपदं तिङन्तं भवतु इत्यर्थः न लभ्यते खलु। अतः भेदः अत्र विशेषेण एकः अन्यः अपि वक्तव्यः। अतः समासाः षड्विधाः एव वक्तव्याः इति अन्ये केचन कथयन्ति विद्वांसाः। समीचीनम्। इति सर्वसमासशेषप्रकरणम्। इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमायां सर्वसमासशेषप्रकरणं समाप्तम्। इति एतावता लघीयः इदं प्रकरणम् अथवा लघु इदं प्रकरणम् अस्माभिः झटिति एव समाप्तं। कुतः सद्यः सपदि समाप्तम् इति कृत्वा तत्र एते सर्वेपि विषयाः चर्चितपूर्वाः एव। गतप्रकरणेषु अस्माभिः विस्तरेण, समासप्रकरणे विस्तरेण, सूक्ष्मतया च पठिताः वर्तन्ते इति कृत्वा इतः परम् अस्माकम् अग्रिमस्य प्रकरणस्य आरम्भः भविष्यति। तच्च प्रकरणं सर्वसमासान्तप्रकरणम् इत्युच्यते। तस्मिन् केचन यद्यपि तत्तत् समासे अस्माभिः ते समासान्तप्रत्ययाः तत्तत् समाससम्बद्धाः पठिताः, परन्तु अत्र तु सर्वे अपि समासान्तप्रत्ययाः मिश्रिताः सूत्रैः। एकेनैव सूत्रेण बहूनां समासानां कश्चन एकः समासान्तप्रत्ययः उच्यते। अतः पृथक्तया तेषां सूत्राणाम् अत्र सङ्ग्रहः कृतः भविष्यति। पठिष्यामः, अग्रिमपाठे स्पष्टी भविष्यति विषयः। ततः परं वयम् अलुक्समासप्रकरणं पठिष्यामः। ततः परं वयं समासाश्रयविधिप्रकरणं पठिष्यामः। इति एतत् प्रकरणत्रयम् अस्माकं पुरतः वर्तते। एतत् प्रकरणत्रयम् अपि यदि समाप्तं भविष्यति तर्हि चिन्तयन्तु यत् समासजगत्, पाणिन्यष्टाध्याय्यां समासजगत् अथवा समासप्रपञ्चम् अपि समग्रं वयं स्वकीयायां बुद्धौ अथवा स्वकीयायां मुष्टौ बन्धुं शक्ष्यामः। भवतु तर्हि अद्यतनपाठस्य मङ्गलम् अत्रैव कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।